श्रीगणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवासस्तनूभिः व्यशेम देवाहितयदायुः स्वस्ति न इन्द्रो वृधश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्ददातु। ॐ शान्ति शान्ति शान्तिः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं व्रतं वच्मि सत्यं वच्मि अवतं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मय त्वमानन्दमयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्ततिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं स्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्यं वर्णादिं तदनन्तरम् अनुस्वारपरतरम् अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं सहिता सन्धिः शैषा गणेशविद्या गणकऋषि निश्चितगायत्री छन्दः गणपति देवता। ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं गदं च वरदं च हस्ते बिभ्राणमुषध्वजं रक्तोलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सुश्चादौ प्रकृते पुरुषात् पराम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदथर्वशीर्ष योधीते स ब्रह्म भूयाय कल्पते स विघ्नैः बाध्यते स सर्वथा सुखमेधते स सायमदीयानो दिवसं कृतं पापं नाशयति रात्रदीयानो रात्रिं कृतं पापं नाशयति सायं प्राणप्रयुञ्जानो अपापो भवति धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षाय अशिष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यय् कामामधीते तन्तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्था मनस्वान् जपति स विद्यावान् भवति इत्यत्रैवनवाक्यं ब्रह्माद्या वर्ण विद्यात् न भवेति कदाचनेति। यो दुर्वाङ्कुरे रजति स वैश्रवणोपमो भवति यो लाजोर्यजति स यशोवान् भवति स मेधावान् भवति यो यदि मोदकसहस्रेण यजति संवाञ्छितफलमवाप्नोति यस्साज्यसमितिर्भिर्यजति स सर्वं लभते। अष्टो ब्राह्मणान् संनिग्रहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्या प्रतिमा सन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते
स सर्वविद् भवति स सर्वविद् भवति ये एव वेद इत्युपनिषद। ॐ गं गणपतये नमः इति अथर्ववेदीय गणपति अथर्वशीर्ष उपनिषदं समाप्तम्।